ॐ श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरः गुरु साक्षान्महेश्वरः गुरुरेव जगत्सर्वं तस्मै श्रीगुरवे नमः ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनम् ध्यायेत्सर्वविघ्नोपशान्तये वक्रतुण्डमहाकायकोटिसूर्यसमप्रभा निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा अगजानन पद्मार्कम् गजाननमहर्निशम् अनेकदन्तम् भक्तानाम् एकदन्तमुपास्महे गणपतये नमः ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् श्रीमहाविष्णवे नमः ॐ हरशम्भो महादेवविश्वेशामरवल्लभा शिवशङ्करसर्वात्मन्नीलकण्ठनमोऽस्तु ते ॐ शिवाय नमः ॐ जपाकुसुमसङ्काशं काश्यपेयम् महाद्युतिम् ध्वान्तारिं सर्वपापघ्नम् भास्करं प्रणमाम्यहम् आदित्याय नमः ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरिनारायणि नमोऽस्तु ते श्रीमहादेव्यै नमः अनन्तम् वासुकिम् शेषम् पद्मनाभम् च कम्बलम् शङ्खपालम् धार्तराष्ट्रम् तक्षकम् कालियम् तथा एतानि नव नामानि नागानाम् च महात्मनाम् सायङ्काले पठेन्नित्यम् प्रातःकाले विशेषतः तस्य विषभयम् नास्ति सर्वत्र विजयी भवेत् नागाय नमः ॐ उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नृसिंहम् भीषणम् भद्रम् मृत्युम् मृत्युम् नमाम्यहम् श्रीमद्योगानन्दगुरुनरसिंहाय नमः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः श्रीकृष्णाय नमः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनामवरानने ॐ श्रीरामचन्द्राय नमः ॐ मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमतां वरिष्ठम् वातात्मजं वानरयोथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये ॐ हनुमते नमः ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा श्रीसरस्वत्यै नमः या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवे सदा पूजिता सा माम् पातु सरस्वती भगवती निःशेषचाड्यापः लक्ष्मीं क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीं भूतसमस्तदेववनिताम् लोकैकदीपाम् पुराम् श्रीमन्मन्धकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् श्रीमहालक्ष्मी नमः ॐ त्र्यम्बकञ्यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारकमिव बन्धनान् मृत्योर्मक्षेयमामृतात् ॐ रुत्राय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् दिवाकराय विद्महे प्रभाकराय धीमहि तन्नः सूर्यः प्रचोदयात् महादेव्यी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ कायेन वाचा मनसेन्द्रियैर्वा बुद्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ शान्तिः शान्त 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 हरिः ॐ